श्रीगणेशाय नमः। श्रीसूर्याय नमः। अथ सूर्यकवचम्। ॐ अस्य श्रीसूर्यकवचस्तोत्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः। सूर्यो देवता सूर्यप्रीत्यर्थे पाठे विनियोगः। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचशुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम्। दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलम्। ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटमेडमितद्युतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मं घृणिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः। रक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके। ददाति यः करे तस्य वशगाः सर्वसिद्धयः। शुष्णातो यो जपेन् सम्यग् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। इति श्रीसूर्यकवचम् सम्पूर्णम्। अथ सूर्यस्तोत्रम्। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडां च दुस्सहाराजं जायते सततं नृणां। पीडानाशाय राजेन्द्र नामानि शृणु भास्वर। सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः। आदित्यः सविता सूर्यः पूषार्कः शीघ्रगोरविः। भगस्त्वष्टार्यमाहंसो अन्निस्तेजो निधिर्हरिः। दीननाथो दिनकरः सप्तशक्तिः प्रभाकरः। विभावसुर्वेदकर्ता वेदांगो वेदवाहनः। हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः। पद्मिनी बोधको भानुर्भास्करः करुणाकरः। द्वादशात्मा विश्वकर्मा लोहितांगस्तनोनुदः। जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः। भूताक्षयो ग्रहपतिः सर्वलोकनमस्कृतः। जपाकुसुमसङ्काशो भास्मानदितिनन्दनः। ध्वान्ते भसिंह सर्वात्मा लोकनेत्रो विकर्तनः। मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः। जगत्कर्ता जगत्साक्षी शनैश्वरपिता जयः। सहस्ररश्मितरणिर्भगवान् भक्तवत्सलः। विवस्वानादिदेवस्य देवदेवादिवाकरः। धन्वन्तरिर्व्याधिहर्ता दुर्कुष्ठविनाशकः। चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः। लोकशाकापहर्ता च कमलाकर आत्मभूः। नारायणो महादेवो रुद्रः पुरुषेश्वरः। जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः। इन्द्रो नलो यमस्यैव नैऋतो वरुणो नीलः। श्रीध ईशान इन्दुस्स भौमः सौम्यो गुरुः कविः। सौरिर्विधुन्तदः केतुः कालः कालात्मको विभुः। सर्वदेवमयो देवः कृष्णः कामप्रदायकः। य एतैर्नामभिर्मन्त्यो भक्त्या स्तौति दिवाकरम्।
सर्वापापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं ननीयजम् इति श्रीभविष्यपुराणे आदित्यस्तोत्रं सम्पूर्णम्। ॐ श्रीगणेशाय नमः। श्रीसूर्याय नमः। अथ सूर्यकवचम्। ॐ अस्य श्रीसूर्यकवचस्तोत्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः। सूर्यो देवता सूर्यप्रीत्यर्थे पाठे विनियोगः। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचः शुभम् शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम् दैदीप्यमानमुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटमेडमितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं घृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः रक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करे तस्य वशगाः सर्वसिद्धयः शुष्णातो यो जपेन् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति इति श्रीसूर्यकवचम् सम्पूर्णम्। अथ सूर्यस्तोत्रम्। नवग्रहाणां सर्वेषां सूर्यादीनां पृथक् पृथक् पीडां च दुस्सहाराजं जायते सततं नृणाम् पीडानाशाय राजेन्द्र नामानि शृणु भास्वर सूर्यादीनां च सर्वेषां पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पूषार्कः शीघ्रगोरविः भगस्त्वष्टार्यमाहंसो अन्निस्तेजो निधिर्हरिः दीननाथो दिनकरः सप्तशक्तिः प्रभाकरः विभावसुर्वेदकर्ता वेदांगो वेदवाहनः हरिदश्वः कालवक्त्रः कर्मसाक्षी जगत्पतिः पद्मिनी बोधको भानुर्भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तनोनुदः जगन्नाथो रविन्दाक्षः कालात्मा कश्यपात्मजः भूताक्षयो ग्रहपतिः सर्वलोकनमस्कृतः जपाकुसुमसङ्काशो भास्मानदितिनन्दनः ध्वान्ते भसिंह सर्वात्मा लोकनेत्रो विकर्तनः मार्तण्डो मिहिरः शूरस्तपनो लोकतापनः जगत्कर्ता जगत्साक्षी शनैश्वरपिता जयः सहस्ररश्मितरणिर्भगवान् भक्तवत्सलः विवस्वानादिदेवस्य देवदेवादिवाकरः धन्वन्तरिर्व्याधिहर्ता दुर्कुष्ठविनाशकः चराचरात्मा मैत्रेयो मितो विष्णुर्विकर्तनः लोकशाकापहर्ता च कमलाकर आत्मभूः
नारायणो महादेवो रुद्रः पुरुषेश्वरः जीवात्मा परमात्मा च सूक्ष्मात्मा सर्वतोमुखः इन्द्रो नलो यमस्यैव नैऋतो वरुणो नीलः श्रीध ईशान इन्दुस्स भौमः सौम्यो गुरुः कविः सौरिर्विधुन्तदः केतुः कालः कालात्मको विभुः सर्वदेवमयो देवः कृष्णः कामप्रदायकः य एतैर्नामभिर्मन्त्यो भक्त्या स्तौति दिवाकरम् सर्वापापविनिर्मुक्तः सर्वरोगविवर्जितः पुत्रवान् धनवान् श्रीमान् जायते सनसंशयः रविवारे पठेद्यस्तु नामान्येतानि भास्वतः पीडा शान्तिर्भवेत्तस्य ग्रहाणां च विशेषतः सद्यः सुखमवाप्नोति चायुर्दीर्घं ननीयजम् इति श्रीभविष्यपुराणे आदित्यस्तोत्रम् सम्पूर्णम्।